ॐ श्री कालभैरवाय नमः। भक्तजनों, आज हम आपके लिए देवों के देव महादेव के सबसे शक्तिशाली अवतार श्री कालभैरव जी का महामंत्र श्रवण कराने जा रहे हैं। यह दिव्य महामंत्र समस्त ग्रह बाधा, शत्रु बाधा और सभी प्रकार से आपको सुरक्षित रखेगा। भयंकर काल सर्प दोष और पितृदोष से भी यह रक्षा करने वाला है। भगवान श्री काल भैरव को देवों के देव महादेव का पांचवा अवतार माना गया है। भगवान शिव शंकर के अंश से ही इनकी उत्पत्ति हुई थी, जिन्हें शिव का पांचवा अवतार माना गया है। महादेव के रुद्र रूप काल भैरव को तंत्र साधना का देव माना जाता है। इसलिए तंत्र मंत्र की साधना निर्विघ्न संपन्न करने के लिए सबसे पहले काल भैरव जी की आराधना की जाती है। काल भैरव शत्रुओं और संकट से भक्तों की रक्षा करते हैं। सभी शक्तिपीठों के पास भैरव बाबा के जागृत मंदिर जरूर ही होते हैं। इनकी उपासना के बिना देवी माँ की उपासना भी अधूरी मानी जाती है। हमारे सत्य सनातन धर्म में देवताओं में भैरव का बहुत ही महत्व है। इन्हें काशी के कोतवाल के रूप में भी जाना जाता है। भगवान श्री काल भैरव के दो रूप हैं। एक बटुक भैरव जो सौम्य मूर्ति हैं और अपने भक्तों को अभय प्रदान करते हैं, और दूसरा श्री काल भैरव जो दंडनायक के रूप में जाने जाते हैं और अपराधियों के लिए दंड प्रदान करते हैं। भैरव शब्द के तीन अक्षर हैं, जिनमें ब्रह्मा, विष्णु और महेश तीनों की शक्तियाँ समाई हुई हैं। भगवान श्री काल भैरव जी की कृपा प्राप्त करने के लिए आइए भगवान श्री काल भैरव जी के दिव्य महामंत्र को श्रवण करते हैं। ॐ तीक्ष्णदंष्ट्र महाकाय कल्पान्तदहनोपमा भैरवाय नमस्तुभ्यं अनुज्ञां दातुमर्हसि। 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 तीक्ष्णदंष्ट्र महाकाय। कल्पान्तदहनोपमा भैरवाय नमस्तुभ्यम् अनुज्ञां दातुमर्हसि। तीक्ष्णदंष्ट्रमहाकाय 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 कल्पान्तदहनोपमा भैरवाय नमस्तुभ्यम् अनुज्ञां दातुमर्हसि। तीक्ष्णदंष्ट्र महाकाय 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 कल्पान्तदहनोपमा भैरवाय नमस्तुभ्यम् अनुज्ञां दातुमर्हसि। तीक्ष्णदंष्ट्रमहाकाय कल्पान्तदहनोपमा भैरवाय नमस्तुभ्यं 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 अनुज्ञां दातुमर्हसि। तीक्ष्णदंष्ट्रमहाकाय कल्पान्तदहनोपमा भैरवाय नमस्तुभ्यम् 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 अनुज्ञां दातुमर्हसि। तीक्ष्णदंष्ट्रमहाकाय कल्पान्तदहनोपमा भैरवाय नमस्तुभ्यं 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 अनुज्ञां दातुमर्हसि।